व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतभृतैरंशभिः प्लावयन् माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति पटले सम्बद्धाः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः समेपि जनाः सम्बद्धाः मध्ये तत्र कार्यविशेषे संलग्नात् तत्र बहुकालपर्यन्तं व्यवधानं सञ्जातं व्याख्यानविषये अद्य पुनः पूर्वत् प्रारभ्यते। तत्रादौ विचारः भवति यत् इतः पूर्वं पञ्चमम् आह्निकं यावद् व्याख्यानं महाभाष्यस्य सञ्जातं वर्तते। अद्यतः षष्ठम् आह्निकम् आरभ्यते। तत्र सूत्रं वर्तते सर्वादीनि सर्वनामानि। अत्र सर्वनामानि इत्यत्र एकशेषः तन्त्रं वा तो सर्वनामानि सर्वनामानि इति सर्वनामानि तो सर्वेषां नाम इति सर्वनाम अर्थात् एकः सर्वनामानि इति शब्दः सर्वार्थवाचकः। तो सर्वार्थवाचकानि सर्वादीनि इत्यत्र बहुव्रीहि समासः सर्वः सर्व इति शब्दः आदिः यस्य समुदायस्य असौ सर्वादि समुदायः। तत्र समेषां तत्र प्रातिपदिकानां तत्र ज्ञानात् सर्वादीनि सर्वादिगण पठितानि सर्वाणि यानि शब्दानि सन्ति तेषां समेषां तत्र सर्वनामानि सर्वनामसंख्यानि इत्यर्थः एवं भवति। तेन सर्वार्थवाचकानि सर्वादिगण पठितानि शब्दस्वरूपाणि सर्वनामसंज्ञकानि भवन्ति इति सूत्रार्थः। अत्र विचारः यद्यपि भाष्ये भविष्यति पूर्वं तत्र कश्चन विचारः भवति यदा तत्र चित्रः गावः यस्य असौ चित्रु इत्युक्ते तत्र चित्रगो भिन्नः कश्चन चित्रगोस्वामी तत्र गृह्यते न तु गोः ग्रहणं भवति न तु चित्रस्य ग्रहणं भवति। तथैव अत्रापि यदा बहुव्रीहि समासः क्रियते तदा विश्वादीनां तु सर्वनाम संज्ञा भविष्यति सर्वशब्दस्य न भविष्यति इति कश्चन प्रश्नः भवति। तत्र विचारः भवति यत्र यतो हि बहुव्रीहि समास विषये तत्र द्विधा प्रवृत्तिर् जायते। तत्र तद्गुण संविज्ञान बहुव्रीहि अतद्गुण संविज्ञान बहुव्रीहि। तद्गुण संविज्ञान बहुव्रीहि इत्यस्य किं तात्पर्यम् अतद्गुण तत्र संविज्ञानस्य किं तात्पर्यम् इति विषये उच्यते। तस्य गुणः इति तद्गुणः तद्गुणस्य संविज्ञानम् तद्गुणसंविज्ञानम् तस्य अन्यपदार्थस्य गुणाः उपलक्षणानि तेषां कार्ये संविज्ञानम् तद्गुणसंविज्ञानम्। तात्पर्यम् इत्थमस्ति तत्र सर्वत्र सम्बन्धः एव निर्धारकाः भवन्ति तद्गुणसंविज्ञानविषये अतद्गुणसंविज्ञानविषये। तो यत्र संयोग समवायनतर सम्बन्धेन सम्बन्धन्य पदार्थः तत्र तद्गुणः संयोग समवाय भिन्न संबंधेन यत्र संबंधी अन्य पदार्थः भवति तत्र अतद्गुणः भवति। यथा अत्र
चित्राः गावः यस्य अत्र संयोग समवाय भिन्न संबंधः वर्तते स्वस्वामी भाव संबंधः। तो एवं संयोग समवाय भिन्न संबंधेन अत्र संबंधी पदार्थः वर्तते अन्य पदार्थः वो स्वामी रूपः। अतएव अत्र अतद्गुणसंज्ञान बहुव्रीहि भवति। यतो हि अत्र सर्वशब्दः सर्वादि समुदायस्य अवयवः वर्तते। अवयवावयिनोः समवायः, अतः अत्र सर्वशब्दः समवाय संबंधेन तत्र संबंधी भवति अन्य पदार्थः समुदाय रूपः। तेन अत्र तद्गुणसंज्ञान बहुव्रीहि स्वीक्रियते। फलतः अत्र सर्वशब्दस्यापि सर्वनाम संज्ञा भवति, तत्र न कश्चन दोषः एवं विचारः अत्र भवति। अत्र यः विचारः अत्र उत्पद्यते भाष्य विषये, तत्र समास विषये सर्वादीन इत्यत्र कः समासः इत्यत्र विचारः भवति। सर्वादीन सर्वनामानि इत्यत्र सर्वादीन इत्यत्र इति कोऽयं समासः। यद्यपि अत्र सर्वादीन इति नपुंसक निर्देशः वर्तते, यतो हि आदिशब्दः नित्यपुल्लिङ्गः। यदा नित्यपुल्लिङ्गः भवति तदा सर्वादिः या सर्वादयः एवं रूपेण तत्र विग्रहः स्यात्, किन्तु सर्वादीन सर्वनामानि इत्यत्र सर्वादीन इति नपुंसकलिङ्गस्य पाठः वर्तते। नपुंसक बहुवचन निर्देशादेव इति निश्चितं भवति, यत्र अत्र बहुव्रीहि समासः। अन्य शंकायाः तत्र प्रश्नः एव न भवति। अतः सर्वादीन इति कोऽयं समासः इति प्रश्नः एव यद्यपि सम्यक् नास्ति, तर्हि कथम् अयं प्रश्नः सञ्जातः इति विषयेपि कश्चन विचारः भवितुमर्हति। एवं तर्हि किमर्थम् अत्र बहुव्रीहिरेव आघोषित बहुव्रीहि तत्पुरुषो एकशेषः, एवं तत्र विचारः भवति। तत्र सारूप्यम् अर्थं सर्वश्चासु आदिः इति सर्वादिः इत्यत्र शब्दः उपादीयते, किन्तु एतस्य प्रयोजनं नास्ति। अनन्तरं तत्र सर्वः आदिः येषां तानि सर्वादीनि एवं रूपेण तत्र बहुव्रीहि समासोऽपि उच्यते। अत्र नपुंसकमनुपंसकेन एकवचने सरतस्याम् इति इत्यनेन तत्र बहुवचनस्यापि स्थितिः भवति। तेन अत्र सर्वादीनि इत्येव बहुव्रीहि समासः इत्येव उच्यते इति सर्वं विचार्य एव भाष्यकारः समादधाति बहुव्रीहिरित्याह। कोऽयं विग्रहः, तत्र विग्रहः कीदृशः भवति, तो सर्वशब्दः आदि येषां तानि इमानि इत्यर्थ इति, अर्थात् सर्वशब्दः आदि येषां भवति तानि शब्दस्वरूपाणि इमानि सर्वादीनि कथ्यन्ते। प्रश्नः तथैव, यतो हि यद्येवं सर्वशब्दस्य सर्वनाम संज्ञा न प्राप्नोति, अर्थात् सर्वशब्दः आदि येषां तानि सर्वादीनि इत्युच्यते, तदा सर्वशब्द अन्य पदार्थस्यैव ग्रहणात् तो सर्वभिन्नः एव कश्चन समुदायः तत्र गृहीतः स्यात्। तेन विश्वादीनां तु सर्वनाम संज्ञा स्यात्, सर्वशब्दस्य सर्वनाम संज्ञा न स्यात् इति धिया भाष्यकारः स्वयमेव कथयति। यद्येवं सर्वशब्द सर्वसंज्ञा सर्वनाम संज्ञा न प्राप्नोति, प्रश्नः भवति किं कारणं न प्राप्नोति, अन्य पदार्थत्वात् बहुव्रीहि। बहुव्रीहि अयम् अन्य पदार्थे वर्तते। तेन यत् अन्यत् सर्वशब्दात् तस्य सर्वनाम संज्ञा प्राप्नोति। तो सर्वशब्दात् अन्याः ये शब्दाः सन्ति तेषां सर्वनाम संज्ञा तु प्राप्त भविष्यति, किन्तु सर्वशब्दस्य सर्वनाम संज्ञा न भविष्यति। वदत्यपि तद् यथा चित्रगुः आनीयताम् इत्युक्ते यस्य ताः गावः भवन्ति स आनीयते न गावः। अर्थात चित्रगुः चित्राः गावः यस्य सः चित्रगुः इति समासः। अत्र एव चित्रगुः आनीयताम् इत्युक्ते तो यस्य चित्राः गावः भवन्ति तद् रूपः कश्चन चित्रगुः स्वामी तत्र आनीयते, न तु गावः आनीयन्ते। एवं रूपेण तत्र विचारः जायते। भगवान् भाष्यकारः अत्र विचारयति नैष दोषः भवति हि बहुव्रीहो तद्गुण संविज्ञानमपि
अर्थात बहुव्रीहि समास विषय यथा पूर्वस्माभिः तद्गुणसंविज्ञान बहुव्रीहि अतद्गुणसंविज्ञान बहुव्रीहि इति द्वैविध्यं वर्तते बहुव्रीहि समास विषये। अतः भगवान् भाष्यकारः समादाते भवति बहुव्रीहि तद्गुणसंविज्ञानमपि यथा तद्यथा चित्रवाससम् आने लोहितोष्णीषाः ऋत्विजाः प्रचरन्ति इति उदाहरणं वर्तते। चित्राणि वासांसि यस्य सः चित्रवासा तं चित्रवाससम् आने। अत्र तत्र चित्राणि वासांसि यानि सन्ति तेषां तानि अन्य पदार्थे संयोग संबंधेन वर्तन्ते। अस्माद् हेतोः अत्र संयोग संबंधेन संबंधी भवति अन्य पदार्थः तेन चित्रवासधारी यः कश्चन जनः तस्य आनयनं भवति चित्रवासोभिः सहैव। एवं लोहितोष्णीषाः ऋत्विजाः चरन्ति। तो लोहिताः उष्णीषाः सन्ति येषां ते लोहितोष्णीषाः। अत्रापि लोहिताः उष्णीषाः संयोग संबंधेन तत्र ऋत्युक्षु शिरसि राजन्ते इति कृत्वा तत्र लोहितोष्णीषाः ये लोहितोष्णीषधारिणः ये ऋत्विजाः सन्ति तेषां तत्र आनयनं भवति। अतएव अत्र भगवान् भाष्यकारः प्रतिपादयति तद्गुणः आनीयते तद्गुणाश्च प्रचरन्ति। अर्थात तादृश विशेषण विशिष्टा यः अन्य पदार्थः सः आनीयते तादृश विशेषण विशिष्टा ये ऋत्विजाः अन्य पदार्थत्वेन गृहीताः ऋत्विजाः ते प्रचरन्ति एतेषाम् एवं रूपेण ग्रहणं भवति। अत्रापि तद्गुण संविज्ञान विषये कैयटः प्रतिपादयति तस्य अनपदार्थस्य गुणाः उपलक्षणानि तेषामपि कार्ये संविज्ञानं तद्गुण संविज्ञानम् एवं रूपेण प्रतिपादितम्। अत्र उदाहरणानि अपि तत्र दत्तानि। तत्र चित्रगुः आनीयताम् इत्र स्वाभाव संबंधः षष्ठ्यर्थं स्वविशेषोपलक्षित स्वामिनः एवं न तु गवां दंडी विषाणी चानीयताम् इत्यत्र संयोग समवाय संबंधे। दंडी इत्यत्र संयोग संबंधः विषाणी इत्यत्र समवाय संबंधः। तो एवं लक्षणेन संबंधेन संबंधिनि कार्ये विज्ञायमान उपलक्षणस्य अंतर्भावो भवति एवं रूपेण तत् प्रतिपादितम्। अत्र पुनः एका शंका एवं रूपेण एतस्य विचारः संजातः यत्र सर्वादीन इत्यत्र कः समासः। तो सर्वादीन इत्यत्र बहुव्रीहि समासः तत्रापि तद्गुण संविज्ञान बहुव्रीहि एवं रूपेण भाष्यकारेण अत्र समाहितम्। अनन्तरं पुनः प्रश्नः भवति सर्वनामानि इत्यत्र। अत्र सर्वनामानि सर्वेषां नामानि इति सर्वनामानि अत्र षष्ठी तत्पुरुष समासः। सर्वनामानि इत्यत्र पूर्वपदात् संज्ञाया मगः अत्र णत्वं कथं न भवति। यतो हि सर्वनाम शब्दः संज्ञावाचकः वर्तते। तत्र पूर्वपदं सर्व इति तत्र णत्वस्य निमित्तं रेफः वर्तते। अतः पूर्वपदस्थान् निमित्तात् परस्य उत्तरपदार्थस्य नाम घटकस्य नकारस्य अत्र णत्वं करणीयं। तर्हि णत्वं कथं न भवति इति विचारः आयाति। भगवान् भाष्यकारः कथयति तस्य प्रतिषेधो वक्तव्यः। तत्र यतो हि नित्यं णत्व प्राप्तिः तस्य वारकं किमपि अन्यत् सूत्रं नास्ति इति कृत्वा अत्र णत्वं करणीयमेव। सर्वनामानि इति स्यात्। सर्वनामानि इति कथम् इति प्रश्नः। तत्र वार्तिककारः एतस्य विषये कथयति सर्वनाम संज्ञायां निपातनात् णत्वाभावः एवं रूपेण। सर्वनाम संज्ञायां निपातनात् णत्वं न भविष्यति। अर्थात अत्र सूत्रकारः यत् सर्वनामानि इत्येवं रूपेण उपदेशं तस्य सूत्रस्य कृतवान् अनेन ज्ञायते अत्र
तो उपदेष्टा यः सूत्रकारः वर्तते स णत्वं तत्र न वाञ्छति, णत्वस्य निषेधं विदधात् निपातनात्, अतः सर्वनाम संज्ञा निपातनात् णत्वं न भविष्यति। एवं रूपेण तत्र भाष्यकारः व्याख्याति। प्रश्नः भवति यत् किमेतत् निपातनं नाम? अत्र निपातनं किम्? यतोहि तत्र णत्वाभाव विषये तत्र हेतुद्वयं दातुं शक्यते। प्रथमा भवति यत्र णत्वस्य निषेधः स्यात् केनापि, अनन्तरं भवति तत्र निपातनात् तस्य णत्वाभाव प्रतिपादनम्। अत्र किमेतत् तत्र यतो यत्र भाष्यकारः निपातनात्वं न भविष्यति इति उक्तवान्, तो णत्वाभावः प्रतिषेधेनापि वक्तुं शक्यते, निपातेनापि वक्तुं शक्यते। तर्हि निपातनात् णत्वं न भविष्यति इति कथनं किमर्थं वर्तते? अतएव भाष्यकारः तत्र तथैव प्रतिपादयति किमेतन्निपातनं नाम, अर्थात् निपातनं नाम किम्? तत्र प्रतिप्रश्नः भवति, अथ कः प्रतिषेधो नाम? अर्थात् तत्र प्रतिषेधेनापि णत्वाभावः भवितुं शक्नोति, निपातनेनापि णत्वाभावः भवितुं शक्नोति। तर्हि निपातनं नाम किम्? अत्र अथ कः प्रतिषेधो नाम इति प्रश्नद्वयम् अत्र सञ्जातम्। तत्र उभयोः व्याख्यानं विदधाति भाष्यकारः। अविशेषेण किंचित उक्त्वा विशेषेण न इत्युच्यते, तत्र व्यक्तम आचार्यस्य अभिप्रायो गम्यते, इदं न भवति। तत्र प्रतिषेधस्य व्याख्यानं विदधाति। अविशेषेण सामान्येन, तो सामान्येन किंचित उक्त्वा न कार्यविशेषम् उक्त्वा, तत्र विशेषेण न इत्युच्यते। विशेषेण सामान्य, तत्र सामान्य विधिना तत्कार्यं भवति, किन्तु क्वचित् स्थल विशेषे तत्कार्यं निषिध्यते। तस्माद् हेतोः न इत्युच्यते, तत्र व्यक्तम आचार्यस्य अभिप्रायः गम्यते, इदं न भवति। अर्थात् एतत् कार्यम् एतस्मिन् प्रयोग विषये न भवति। यथा सर्वनामानि इत्यत्र नाम इत्यत्र न घटकस्य, नकारस्य, नाम इत्यत्र नकारस्य णत्वं न भवति पूर्वतः संज्ञायामगः, अत्र तस्य निषेधः भवति इति वक्तुं शक्यते। निपातनमपि एवं जातीयकमेव, अर्थात् निपातनेनापि यत्र कार्याभावः सम्पाद्यते तथैव तत्रापि भवति। अविशेषेण णत्वम् उक्त्वा विशेषेण निपातनं क्रियते, तत्र व्यक्तम आचार्यस्य अभिप्रायः गम्यते, इदं न भवति। यदा उभयोः स्वरूपम् अत्र समानमेव प्राप्यते, निषेधेनापि तथा वक्तुं शक्यते, निपातनेनापि तथैव वक्तुं शक्यते। तर्हि किमर्थम् अत्र निपातनं विहितं, निषेधो न विहितः, प्रतिषेधो न विहितः? एतस्य किं कारणं? किमर्थम् एतादृशम् आचरितं भगवता भाष्यकारेण इति कश्चन विचारः आयाति मनसि। तस्य विषये उपपद्यते, न च निपातनात् चाणत्वं स्यात् यथा प्राप्तं चणत्वं। तात्पर्यं किम्? निपातनात् च अणत्वं स्यात्, अर्थात् सर्वनामानि इत्यत्र अणत्वं भवति, यथा प्राप्तं चणत्वम्। अत्र यथा प्राप्तं चणत्वं भवति। तात्पर्यं किम्? अर्थात् पूर्वपदात् संज्ञायामगः इति सूत्रेण पूर्वणत्वं भवतु, अनेन तस्य अभावः सम्पादनं भवतु। इत्थं कथं न क्रियते? यथा च प्रतिपादित प्रदीपकारः, प्रतिषेधस्य हि निवृत्तौ एव तात्पर्यं
निपातनस्य तु तद्रूप साधुत्व प्रतिपादने न तो रूपांतर निवृत्तो इति भाव। अर्थात प्रतिषेध से ही निवृत्तौ एव तात्पर्य, णत्वस्य निवृत्तिः। निपातन तत्र निपातनस्य तद्रूप साधुत्व तद्रूपमेव साधु भवति इति भेदः, न तो रूपांतर निवृत्ति। निपातनस्य तात्पर्य में भवति, अर्थात सर्वनामानि यत् यादृशं रूपम उपदिष्टं वर्तते सर्वनामानि इति शब्दस्य तद्रूपेण स शब्दः साधुः इति निपातनस्य तात्पर्यम्। प्रतिषेधस्य प्राप्तौ सत्यां निषेधः, पूर्वं तस्य प्राप्तिः भवति अनन्तरं निषेधः भवति इति भिन्नता वर्तते। तो एवं यदा अत्र एवं उच्यते यत् एतस्य प्रतिषेधः तदा गौरवं स्यात्। इतः पूर्वं प्राप्तिः अनन्तरं प्रतिषेधः। निपातन विषये यत् यादृशं स्वरूपम् उद्दिष्टं तत्र णत्वस्य प्राप्तिरेव नास्ति, अणत्वम् एव यत् स्वरूपं वर्तते सर्वनामानि इत्यस्य तत्स्वरूपमेव साधु इति वक्तुं शक्यते। एतादृशं स्वरूपमादाय एव अत्र भाष्यकारेण प्रतिपादितं, ननु च निपातनाच्च अणत्वं स्यात् यथा प्राप्तं च अणत्वं। किमन्येऽपि एवं विधयः, अर्थात् एवं रूपेण कुत्रापि तथा भवति वा यथा अत्रैव तादृशं स्वरूपं प्रतिपाद्यते इति कश्चन प्रश्नः उपपद्यते, तत्र सम्प्राप्यते। भाष्यकारः कथयति अत्रैव एवं नास्ति, अन्यत्र तथा दृश्यते। भवन्ति कुत्र यह इको एणच् इति वचनात् यण् स्यात् यथा प्राप्तश्च इक् श्रूयेत। इकः स्थाने यण् भवति, यथा प्राप्तश्च इक् श्रूयोत, यणो हि साधुत्वं प्रतिपाद्यते, न तु तत्र इकः निवृत्तिं विदधाति। अर्थात तत्र इकः स्थाने यण् इति बुद्धि करणीया। एवं बुद्धेः प्रतिपादनं भवति, कस्यापि निवृत्तिर्न भवति। बुद्धेः निवृत्तिः बुद्धेः प्रवृत्तिर्भवति। एक बुद्धेः निवृत्तिः, यण् बुद्धेः प्रवृत्तिः भवति। एवं रूपेण अत्र इको एण् इति वचनात् यण् स्यात् यथा प्राप्तश्च इक् श्रूयेत एवं रूपेण कथितं। यतो हि अत्र इकः अपि श्रवणं स्यात्, यण् प्रवृत्तिः अपि स्यात्। भाष्यकारः समाधाति एवं नास्ति, नैष दोषः अस्ति अत्र विशेषः। अर्थात अत्र कश्चन भिन्नं स्वरूपं वर्तते। किमस्ति? षष्ठ्या अत्र निर्देशः क्रियते, षष्ठी च पुनः स्थानिनं निवर्तयति। अर्थात यदा प्रथमान्तत्वेन निर्देशः स्यात् तथा इत्थं वक्तुं शक्यते यदि गणिति वचनात् यण् स्यात् यथा प्राप्तश्च इक् श्रूयेत। किन्तु अत्र भिन्ना स्थितिः। अत्र षष्ठ्या निर्देशः वर्तते। षष्ठी किं करोति? षष्ठी च अस्थानिनं निवर्तयति। अत्र षष्ठ्य अत्र अस्थानि किं भवति? इक् इति। तो इक् बुद्धेः निवृत्तिं विधाय यण् बुद्धेः प्रसक्तिं करोति इति सूत्रं, तेन शुद्ध्युपास्यः इत्यादयः प्रयोगाः सिद्ध्यन्ति। अत्र पुनः प्रश्नः भवति, यदा इत्थम् उच्यते तदा तत्र विकरणविषये कर्तरि शप् इति सूत्रं वर्तते। कर्तृर्थे सार्वधातुके परे धातोः शप् स्यात्। अत्र एव लिखितं नास्ति उभयादिगणः पठितेभ्यः धातुभ्यः कर्तृर्थे सार्वधातुके परे शप् स्यात्, एवं नास्ति। यदा तत्र दिवादिभ्यः स्यन्, तुदादिभ्यः शः, स्वादिभ्यः श्नु, क्रादिभ्यः श्न, रुदादिभ्यः श्नम् इत्यादि रूपेण तत्र सूत्राणि सन्ति। रुदादिगण पठितेभ्यः धातुभ्यः कर्तृ सार्वधातुके परे श्नम् स्यात्, क्रादि गण पठितेभ्यः धातुभ्यः कर्तृ सार्वधातुके परे श्न स्यात्। एवं रूपेण तथा प्रतिपादितं वर्तते। तेन ज्ञायते यत् कर्तरि शप् इति सूत्रं प्रबाद्य एतेषां सूत्राणां तत्र तत्र प्रवृत्तिः भवति तत्तद्गणविषये।
अतएव अत्र भाष्यकारः प्रतिपादयति एवं इह तर्हि कर्तरिषप् दिवादिभ्यः शन इति वचनाच्च शन स्यात् यथा प्राप्तश्च शप् श्रूयेत् यतो शपः अपि प्राप्तिर्वर्तते शनः अपि प्राप्तिः वर्तते दिवादिगणपठितेभ्यः धातुभ्यः। भाष्यकारः कथयति एवं नास्ति नैष दोषः शवादेशाः सन्नादयः करिष्यन्ते अर्थात तत्र शपः स्थाने एते शन श श्नम श्नु प्रभृतयः ये प्रत्ययः सन्ति ते आदेश रूपेण शप स्थाने भविष्यन्ति एवं रूपेण कश्चन विचारः आगच्छति। तत्र प्रश्नः भवति यतो हि दिवादिभ्यः शन इत्यादिषु सूत्रेषु शपः श्रवणं नास्ति तर्हि कथं शपः स्थाने एतेषां स्वरूपं स्यात् तत्तर्हि शपः ग्रहणं करणीयम्। भाष्यकारः कथयति न कर्तव्यं प्रकृतम् अनुवर्तते प्रकृतम् अनुवर्तते अर्थात् कर्तर्षप् इति सूत्रात् शपः अनुवृत्तिः दिवादिषु सूत्रेषु भवति यथा तत्र आदिप्रभृतिभ्यः शपः इत्यत्र शपः इत्युक्तं वर्तते तस्यैव शपः अनुवृत्तिः जुहोत्यदिवः श्लुः दिवादिभ्यः शन इत्यादि सूत्रेषु भविष्यति। किन्तु अत्र अधिप्रतिभ्यः शपः इत्यस्य शपः ग्रहणम् अविचार्य एव अविचारित्वा एव अत्र कर्तरि शप् इत्यस्मात् तत्र अनुवृत्तिर्भवति इति भाष्यकारः उक्तवान्। यथा तत्र क्व प्रकृतं कर्तरि शप् इति अत्र पुनः आक्षेपति भाष्यकारः तदवै प्रथमा निर्दिष्टम् षष्ठी निर्दिष्टेन चेहार्थः अर्थात अत्र षष्ठी नास्ति कर्तरिषप् प्रथमा वर्तते तो प्रथमा विभक्तेः सत्वात् अत्र शपः स्थाने शनादयः भवन्ति इत्यस्य अर्थस्य स्वरूपं कथं भवितुमर्हति यतो हि अत्र प्रथमा निर्देशः वर्तते अत्र षष्ठी निर्दिष्टेन च इह अर्थः अर्थात् तत्र षष्ठी निर्देशः यदा स्यात् तदा शपः स्थाने एते शनादयः स्युः एवं रूपेण कश्चन अर्थः स्यात् कथम् अत्र एवं भूतः अर्थः भविष्यति। तत्र भाष्यकारः प्रतिपादयति दिवादिभ्यः इत्येषा पंचमी शप् इति प्रथमायाः षष्ठीं प्रकल्पयिष्यति। अत्र दिवादिभ्यः शन इति सूत्रे दिवादिभ्यः इत्यत्र पंचमी विभक्तिर्भवति शप इत्यस्य तत्र अनुवृत्तिर्जायते तो अत्र शप इत्यत्र या प्रथमा विभक्ति तस्य षष्ठ्यन्तत्वेन प्रकल्पनं भविष्यति तेन दिवादिभ्यः विहितः यः शपः यः शप् प्रत्ययः तस्य स्थाने शनादयः स्युः एवं रूपेण कश्चन अर्थः भविष्यति तस्माद् इत्यत्रस्य इति नियमः। तत्र उच्यते प्रत्ययविधिरयं न च प्रत्ययविधौ पंचम्याः प्रकल्पिका भविष्यति। तत्र प्रत्ययविधे अत्र एतस्याः परिभाषया अत्र प्रवृत्तिरेव न स्यात् कथम् अत्र षष्ठ्याः प्रकल्पनं भविष्यति तदा उच्यते नायं प्रत्ययविधि विहितः प्रत्ययः प्रकृतश्चानुवर्तते विहितः प्रत्ययः प्रकृतश्चानुवर्तते प्रकृतेः अनुवृत्तिर्भवति कथम् अत्र भवितुमर्हति अर्थात् अयं प्रत्ययविधिर्नास्ति विहितः प्रत्ययः प्रकृतश्चानुवर्तते विहितः प्रत्ययः प्रकृतेश्चानुवर्तनं भवति अर्थात् यत्र साक्षात् प्रत्ययविधानं भवति तत्रैव प्रत्ययविधि अत्र तु विहितः यः शप् प्रत्ययः तस्य अनुवर्तनं क्रियते अतः षष्ठ्याः प्रकल्पनं भवितुम् अर्हति इति तात्पर्यः। तदा उच्यते भवतु अत्र तु कथञ्चित् स्यात् किन्तु अव्ययश्रवणानाम् अकच् प्राक्टेः इत्यत्र कथं प्रकल्पनं भवितुम् अर्हति यह तर्हि अव्ययश्रवणानाम् अकच् प्राक्टेः इति वचनात् अकच् स्यात् यथा प्राप्तश्च कः श्रूयेत् यतो हि क प्रत्ययस्य अपवादः अकच् प्रत्ययः तर्हि अकच् प्रत्ययोऽपि स्यात् यथा प्राप्तश्च कः प्रत्ययोऽपि स्यात् उच्यते नैष दोषः अत्र न प्राप्ते के अकच् आरभ्यते स बाधकः भविष्यति यतो हि यत्र यत्र क प्रत्ययस्य प्राप्तिः
यत्र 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 अकच प्रत्ययस्य प्राप्ति सर्वत्र तत्र क प्रत्ययस्य प्राप्ति एवं भूतं किमपि स्थलं नास्ति यत्र अकच प्रत्ययस्य प्राप्ति भवेत् क प्रत्ययस्य प्राप्तिर्न भवेत्। तो ये न प्राप्ते यो विधिरारभ्यते स तस्य बाधको भवति इति नियमेन अत्र क प्रत्ययम् अपवादत्वात् प्रवाद्य अकच प्रत्ययस्य विधानं भवति इति विचार्य भाष्यकारः समादधाति न प्राप्ति इति के अकच आरभ्यते स बाधकः भविष्यति। निपातनमपि एवं जातीयकमेव निपातनमपि तथैव वर्तते अर्थात न प्राप्तेन ते निपातनम आरभ्यते तद बाधकं भविष्यति। तो अत्र णत्वस्य तत्र आवश्यक प्राप्तिः वर्तते तस्य कथंचित् निवृत्ति न भवितुमर्हति किमपि सूत्रं नास्ति निवृत्तिकारकम् अतएव अत्र निपातनात् तस्य णत्वस्य वारणं क्रियते अतः निपातनात् णत्वस्य अत्र वारणं भवति तस्य बाधनं भविष्यति फलतः अत्र णत्वं न भवति इति विचारयति भाष्यकारः। पुनः अत्र विचारः जायते यतर्हि निपातनानि एवं जातीयकानि भवन्ति समस्तते दोषो भवति अर्थात यदा निपातनानि एवं जातीयकानि भवन्ति अर्थात यथा न प्राप्ते अणत्वस्य अवश्य प्राप्तो निपातनात् तत्र अणत्वस्य निषेधः भवति तथैव तत्र एतस्मिन् विषये समानं स्वरूपं वर्तते अर्थात ततः परे अत्र समानः दोषः वर्तते भिन्नं स्वरूपम् अर्थात प्रतिषेधेन यत् कार्यं कर्तुं शक्यते तत् कार्यं निपातेन क्रियते तो समानं स्वरूपं वर्तते तर्हि प्रतिषेधः एव कथं न विहितः निपातनात् तत्र तस्य अभावः कथं विहितः इति कश्चन अन्य विचारः आयाति तस्मिन् विषये भाष्यकारः कथयति इह अन्ये वैयाकरणाः समस्तते विभाषा लोपम् आरभन्ते। अन्ये वैयाकरणाः किं कुर्वन्ति कि तस्मिन् विषये यत्र समं स्वरूपं वर्तते तत्र विभाषा लोपम् आरभते विकल्पेन लोपम् आरभन्ते यथा समो हित ततयोर्वा इति। तो एतत् सूत्रं तत्र भिन्नं वर्तते यतोहि एतत् सूत्रं तावत् पाणिनि शास्त्रे समस्त हित ततयोर अत्र एतत् सूत्रं पाणिनेर्नास्ति कस्यचित् भिन्नस्य व्याकरणस्य वर्तते यस्य उल्लेखं कृतवान् भाष्यकारः समोहित तयोर्वा। तो अन्य वैयाकरणाः तत्र वैकल्पिकं स्वरूपं प्रतिपादयन्ति तो तेन सततं संततं सहितं संहितं इति रूपद्वयं जायते। अत्र भगवान् भाष्यकारः तत्र निपातनात् लोपं करोति यह पुनर्भवान् निपातनात् लोपम् इच्छति अपरस्पराः क्रिया सातत्ये इति यथा प्राप्तं चालोपं संततम् एतन्न सिद्ध्यति। अनेन किम् आयाति अनेन तत्र संततं सततम् इति विषये तत्र भाष्यकारः निपातनात् कार्यं करोति एकत्र मकारस्य लोपं करोति एकत्र न करोति तत् इति शब्दे परे। तो एवं यथा तत्र निपातनात् संततं सततम् इति साधितं तथैव अत्रापि भाष्यकारेण निपातनादेव एतत् स्वरूपं साधितं भगवता भाष्यकारेण अतः निपातनात् कार्यद्वयमपि कर्तुं शक्यते एतस्य तात्पर्यम् आयाति। तो अन्ये ये तत्र आचार्याः सन्ति ते सूत्रेण तत्र वैकल्पिकं कार्यं कुर्वन्ति यथा समोहित तयोर्वा इति इत्युक्तं वर्तते
किन्तु भाष्यकारः अत्र निपातनात् एव इह पुनर्भवान् निपातनात् लोपमिच्छति अपरस्परः क्रिया सातत्ये यथा प्राप्तं चालोपम संततम इति एतन्न सिद्ध्यति एतत् सिद्धं न स्यात्। तो इत्थं भाष्यकारेण एतस्मिन् विषये साधितं यत् निपातनात् एव अत्र णत्ववारणं करणीयं किमपि और प्रतिषेधः न करणीयः इति अनेन सिद्ध्यति। अत्र अयं विचारोऽपि यत्र सम्पन्नः अत्र अतएव भगवान् भाष्यकारः यत्र सम्यक् विचारयति तथैव तादृशं कार्यं तत्र सम्पादयति। यथा अत्र पुराण शब्दः पुरातन शब्दः, तो पुराण शब्देन पुरातन शब्दस्य बाधा प्राप्ता प्रसोदरत्वात् तत्र साधितवान्। एवमेव अन्यत्रापि निपातनात् कार्याणि साध्यन्ते शास्त्रकारैः। अग्रे तत्र विचारः भवति संज्ञोपसर्जन प्रतिषेधः इत्येवं रूपेण। अत्र वार्तिकम् इदं वर्तते संज्ञोपसर्जन प्रतिषेधः, तस्य व्याख्यानं भगवान् भाष्यकारः करोति। संज्ञोपसर्जनी भूतानां सर्वादीनां प्रतिषेधो वक्तव्यः। सर्वो नाम कश्चित् तस्मै सर्वाय देहि अति सर्वाय देहि। तो संज्ञोपसर्जनी भूतानां सर्वादीनां प्रतिषेधो वक्तव्यः, अर्थात सर्वादिगण पठिताः सर्वविश्व प्रभृतयः ये शब्दाः सन्ति ये संज्ञात्वेन येषां व्यवहारः भवति उपसर्जनत्वेन व्यवहारः भवति तेषां सर्वनाम संज्ञा न भवति तात्पर्यम्। एवं रूपेण प्रतिषेधः सर्वनाम संज्ञायाः करणीयः। सर्वो नाम कश्चित् कस्यचित् सर्वानां तर्हि सर्व इति संज्ञावाचकः शब्दः भवति। सर्वेषां नाम तत्र वाचकः न भवति, फलतः अत्र सर्वशब्दस्य सर्वनाम संज्ञा न जायते, तेन सर्वाय देहि इति प्रयोगः जायते। एवं सर्वान् अतिक्रान्तः अतिसर्वः या सर्वम् अतिक्रान्तः अतिसर्वः, अत्र सर्वशब्दः विशेषणं भवति, साक्षात् न प्रतिपादयति, फलतः अत्र सर्वशब्दः उपसर्जनं भवति। तो उपसर्जनत्वात् एतस्य सर्वनाम संज्ञा न भविष्यति, तेन अतिसर्वाय देहि इति तस्य स्वरूपं जायते। तत्र प्रश्नः भवति संज्ञोपसर्जनी भूतानां सर्वादीनां सर्वनाम संज्ञायाः प्रतिषेधः कथं करणीयः स कथं कर्तव्यः इति विचारः। तो पाठात् पर्युदासः पठितानां संज्ञाकरणम्। तो पाठादेव पर्युदासः कर्तव्यः, अर्थात सर्वादिगण पठिताः ये शब्दाः ते शब्दाः यदा संज्ञावाचकाः भवन्ति उपसर्जनत्वेन तेषां प्रयोगः जायते तदा तेषां सर्वनाम संज्ञायाः प्रतिषेधः करणीयः। और शुद्धानां पठितानां संज्ञा कर्तव्य। शुद्धानां पठितानाम् अर्थात सर्वार्थवाचकानां सर्वादीनां तत्र सर्वनाम संज्ञा करणीया इति तात्पर्यम्। सर्वादीनि सर्वनाम संज्ञानि भवन्ति संज्ञोपसर्जनी भूतानि न सर्वादीनि, अर्थात सर्वार्थवाचकानि यानि सर्वादीनि सन्ति तेषां सर्वनाम संज्ञा भवति। संज्ञोपसर्जनी भूतानि अर्थात सर्वार्थवाचकानि यानि न सन्ति तेषां सर्वादिगण पठितानां सर्वनाम संज्ञा न भवति। एवं रूपेण तत्र प्रतिपादितं भगवता भाष्यकारेण। अत्र प्रश्नः भवति अयं नियमः यः भवता प्रतिपाद्यते सः नियमः किं तत्र सामान्य नियमो वा एतेषां तादृशं स्वरूपं करणीयं वा यत् किञ्चित् भिन्नं स्वरूपं भवति किम् अविशेषेण एतत् सर्वेषां विषये नेत्याः विशेषेण च अविशेषेण नहीं विशेषेण तेषां तादृशं स्वरूपं विशेषेण च इति लिखितं वर्तते। तो च शब्दात् अविशेषेण च इत्यर्थः इति कैयटः प्रतिपादयति। अर्थात गणपाठोपलक्षितं विशिष्टं कार्यं यद् वर्तते यथा तदादीनां महा अड्डद्रादिभ्यः पंचभ्यः
इत्यादि ये सन्ति तदर्थमपि पाठ्यविशेषणम् यत् तत्र अन्यत् यत् कार्यं भवति तत् सामान्येन भवति। यथा युष्मदस्मद्भ्यां घषो अस् इत्यादि स्वरूप मात्रम आश्रयं न सन्निवेशापेक्षम्, इसलिए तत् अविशेषेण तद् भवति। तात्पर्यं किम्? येषां सर्वादीनां सर्वादिगण पठितानां तत्र यद् विशेष कार्यं यद् भवति तेषां निषेधाय तत्र विशेषेण इत्युक्तं वर्तते। येषां च तत्र सामान्येन भवति। यथा युष्मदस्मदां घषो अस् इति तत्र स्वरूपमात्रम् आश्रयं न सन्निवेशापेक्षं वर्तते, तर्हि तेषां कृते अविशेषेण भवति। और येषां तु तत्र दादीनाम् अह अड्डत्रादि विपञ्चव्य एव रूपेण यत् उक्तं वर्तते तेषां तत्र विशेषेण वर्तते। अविशेषेणापि वर्तते, विशेषेण वर्तते। किं प्रयोजनम्? अर्थात् सर्वनाम संज्ञायाः निषेधस्य प्रयोजनं किमस्ति? तत्र उच्यते सर्वाद्यानन्तर्य कार्यार्थं, सर्वादीनाम् आनन्तर्येण यदुच्यते कार्यं तदपि संज्ञोपसर्जनी भूतानां मा भूत् इति। अर्थात् सर्वादिगण पठिता ये शब्दाः यदा संज्ञावाचका भवन्ति, यदा उपसर्जनत्वेन तेषां प्रयोगः जायते, तो सर्वादीनाम् आनन्तर्येण अर्थात् सर्वादिगण पठितेभ्यः यत् कार्यम् उच्यते तत् कार्यं तेभ्यः संज्ञावाचकेभ्यः सर्वादिभ्यः अथ च उपसर्जन भूतेभ्यः तत्र सर्वादिभ्यः तत् कार्यं न भवति। अतएव अत्र उच्यते सर्वादीनाम् अन्तरेण यद् उच्यते कार्यं तदपि संज्ञोपसर्ज भूतानां मा भूत् इति। किं प्रयोजनम्? अर्थात् अत्र निषेधस्य किं प्रयोजनं सिद्ध्यति? प्रयोजनं डतरादीनाम् अद्डभावे। तो डतरादीनाम् अद्डभावे प्रयोजनं वर्तते। डतरादीनाम् अद्डभावे प्रयोजनम् अतिक्रांतम् इदं ब्राह्मण कुलम्। तो अत्र अतिक्रांतम् इदं ब्राह्मण कुलं कतरत् इति विषये तत्र अतिकतरत् इति रूपं न भवति, अपि तु अतिकतरं रूपं भवति। अर्थात् अड्डत्रादिभ्यः पञ्चभ्यः इति सूत्रेण अत्र अतिकतर शब्दात् सु इति स्थाने अद्डभावः न जायते इति प्रयोजनं सिद्ध्यति। एवं त्यदाद् विधौ च प्रयोजनम् अतिक्रान्तः अयं ब्राह्मणः तम् अतितद् ब्राह्मणः। अत्रापि अतितत् शब्दात् सुप्रत्यये सति त्यदादीनाम इति सूत्रेण अत्र तत्र अकारः न भवति, अकारान्तादेशः न भवति। अतः तत्र सकारः न भवति, तेन अतितत् ब्राह्मणः इत्येव भवति, अतिसः ब्राह्मणः इति स्वरूपं तस्य न जायते। एवम् अत्र विचारः सञ्जातः। अत्र प्रश्नः भवति किं तत्र संज्ञोपसर्जनी भूतानां संज्ञोपसर्जन प्रतिषेधः इत्यनेन यथा भाष्यकारः प्रतिपादितवान् संज्ञोपसर्जनी भूतानां सर्वादीनां प्रतिषेधो वक्तव्यः। तो किं सामान्येन संज्ञाभूतानां सर्वादीनां उपसर्जनी भूतानां सर्वादीनां समेषां तत्र प्रतिषेधः करणीयः? आहुषित कश्चन भिन्नः विचारः तस्मिन् विषये वर्तते। भाष्यकारः कथयति अत्र कश्चन विशेषः विचारः कथयति संज्ञा प्रतिषेधः तावन्न वक्तव्यः। अर्थात् संज्ञा केवलम् उपसर्जनी भूतानां सर्वादीनां प्रतिषेधः वक्तव्य इत्येव तत्र वक्तव्यं। संज्ञोपसर्जनी भूतानां सर्वादीनां प्रतिषेधः वक्तव्य इति न वक्तव्यम्। कथं न वक्तव्यम्? तत्र उच्यते संज्ञा प्रतिषेधः तावन्न वक्तव्यः, उपरिष्टाद् योग विभागः करिष्यते। अर्थात् एतस्मात् सूत्रात् अनन्तरं यत् सूत्रं वर्तते तत्र योग विभागः भविष्यति। किञ्च तत् सूत्रं पूर्व परावरदक्षिणोत्तरा पराधराणि व्यवस्थायाम् असंज्ञायाम्
इति सम्पूर्णस्य सूत्रस्य स्वरूपं वर्तते। तत्र योग विभागः भवति। प्रथमः योगः भवति पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायाम्। अनन्तरम् अपरः योगः भवति असंज्ञायाम् इति। सर्वादीनि सर्वनामानि इत्यतः सर्वादीनि इत्यस्य अनुवृत्तिर्जायते। तो सर्वादीनि इत्येवं यानि अनुक्रान्तानि असंज्ञायां तानि द्रष्टव्यानि। अर्थात सर्वादिगण पठितानि यानि शब्दस्वरूपाणि तानि असंज्ञायां सर्वनाम संज्ञकानि भवन्ति इति तात्पर्यं भविष्यति। असंज्ञायाम् इत्यस्य योगस्य। अत्र पुनः भाष्यकारः कथयति उपसर्जन प्रतिषेधश्च न कर्तव्यः। उपसर्जनस्य प्रतिषेधः सर्वनाम संज्ञा न करणीया। कथम्? अनुपसर्जयतेषः एव योगः प्रत्याख्यायते तमेव विसम्बध्यामः अनुपसर्जन अत इति। तो अनुपसर्जनात् तेष योगः प्रत्याख्यायते। अर्थात संज्ञोपसर्जन प्रतिषेधः अतः उपसर्जनात् अनुसर्जनात् इति यः योगः तस्य प्रत्याख्यानं करणीयम्। तत्र तमेवम् अभिसम्बध्यामः अनुपसर्जन अत इति एवं रूपेण तत्र अनुसर्जनात् इत्यत्र विचारः भविष्यति। पार्थक्यं तत्र शब्दच्छेदः अनुसर्जन इति अ इति अत इति। प्रश्नः भवति किमिदम् अत इति, अर्थात अत इत्यस्य किं तात्पर्यम्? अत्रोच्यते अकार अतकारौ शिष्यमाणौ अनुपसर्जनस्य द्रष्टव्यौ। तो अ इति यत् स्वरूपं वर्तते, अत इति यत् स्वरूपं वर्तते, तत्स्वरूपं शिष्यमाणौ तौ तत्र अनुपसर्जनस्य द्रष्टव्यौ। अर्थात अनुसर्जनस्य भवति, उपसर्जनस्य न भवति। एतद् विषये तत्र विचारः भवति। कैयटः विचारयति ननु प्रधानेन तदन्त विध्यर्थो योगः प्रारब्धव्यः कौम्भकारेयः इति यथा स्यात् न च अण् इति कृद्ग्रहणं तद्दितोऽपि अणस्ति नहि तदस्ति स्त्री प्रत्यय चानुपसर्जने तदादि नियम अभावात् कार शब्दादपि ङीपि कुंभकारी शब्दात् स्त्रीभ्यो ढक् इति ढक् भविष्यति अनुपसर्जन अत इति सुपां सुलुग् षष्ठ्याः लुक्। एवं तत्र व्याख्यानं कृतवान्। एतस्मिन् विषयेपि तत्र विचारः भूयान् वर्तते। अत्र एतस्य तात्पर्यमस्ति अत्र अनुपसर्जनात् इत्यत्र यत् स्वरूपं वर्तते अनुसर्जयतो हि अनुपसर्जनात् इति शब्दम् आदाय एव अत्र प्रवृत्तिः वर्तते। प्रधानेन तदन्त विध्यर्थो योगः प्रारब्धव्यः। प्रधाने तदन्त विध्यर्थः अर्थात् तदन्तस्य अयं विधिः वर्तते। यथा कुंभकारे इति शब्द साधुत्वाय अत्र अण्यन्तः वर्तते कार इति शब्दः। टिड्ढाण इति सूत्रेण अनन्तत्वात् अत्र कुंभकार इति शब्दात् ङी प्रति कुंभकारी इति स्यात्। अनन्तरं स्त्री प्रत्ययचानुसर्जनेन इत्यादि नियमाभावात् तत्र कार शब्दादपि ङीपि सति कुंभकारी शब्दात् स्त्री विभक्ति ढक् भविष्यति। अत्र अनुपसर्जनात् अ इति आत इत्यत्र सुपांसुल इति षष्ठ्याः अलुक् इति कथितं वर्तते। एतस्य विषये तत्र नागेशभट्टः कैयटस्य प्रत्याख्यानं करोति। तस्य कथयति परे तु प्रत्याख्याते इत्यस्य वार्तिककृता इशेषः अर्थात् वार्तिककारस्य प्रत्याख्यानं भवति न तु सूत्रकारस्य। अनुसर्जन ग्रहणम् अनर्थकं प्रातिपदिकेन तदन्त विधि प्रतिषेधात् इति वार्तिकस्य स्वरूपं वर्तते। तदित्या तेन सिद्धित्याशयः। अनुसर्जनात् इति किमर्थं? बहुकुरुचरा तदन्त विधिना प्राप्नोति अत उत्तरं पठति अनुसर्जन ग्रहणम् अनर्थकम् इति। तो तत्र भाष्यकृत अवतारणेन अत्यत्र भाष्येण च वार्तिकृत सिद्धान्तत्व प्रतीतेः अर्थात एतद् यद् व्याख्यानं वर्तते तत्र वार्तिककारस्य
वार्तिककारस्य प्रत्याख्यानं विदधाति भाष्यकारः, न तु सूत्रकारस्य एतस्य तात्पर्यम् आयाति। तो अत्र अनेन ज्ञायते यत् एतस्मिन् विषये स्त्री प्रत्ययेषु तदादि नियमाभावेन कार्यशब्दस्यापि अत्र स्त्री प्रत्ययान्तत्वानपायात् तस्माद् कदाचित् ढक् स्यात् इति यत् कथनं वर्तते, अतः प्रत्ययग्रहणे इति नियमस्य प्रावृत्ति न तु न्यूनस्य। तो अस्य युवापत्यम् इह एह अपत्यमयोश्च इति फका अनापत्तेः एवं च तन्निषेधेन तस्यैव संग्रहः न तु तद्व्यावर्तस्य न्यूनम् अयम् अधिकारोप्यर्थर्थे ज्ञापकम्। अनेन विवेचनेन तत्र नागेशभट्टः प्रतिपादयति यत् अत्र स्त्रियां यो अण् विहितः तस्यैव ग्रहणं भवति। अत्र अण् प्रत्ययः कुम्भकारः इत्यत्र यः वर्तते सः तादृशः नास्ति, अर्थात् सः प्रत्ययः यः वर्तते सः कृत प्रत्ययः, अत्र तद्धित प्रत्ययान्तस्यैव ग्रहणं क्रियते। अतः अणत्वेन एतस्य ग्रहणमेव न स्यात्। तेन कुम्भकारी इति स्वरूपस्य या सिद्धिः कृता वर्तते सा शोभना नास्ति इत्येवं रूपेण तत्र प्रतिपादनं नागेशभट्टेन गीतं वर्तते। सः विचारः यद्यपि भूयान् वर्तते, एतस्मिन् विषये श्वः सम्यक्तया अहं वदिष्यामि, यतोहि तत्र अत्र विचारः कश्चन भिन्नः आयाति। इति कृत्वा अत्र अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।